अरिहन्ताणं नमो सव्वसिद्धाणं नमो सव्व आयर्याणं नमो सव्व उवज्झायाणं नमो लोये सव्वसाहूणम्। ॐ ह्रीं सम्यक् दर्शनाय नमः। ॐ ह्रीं सम्यक् ज्ञानाय नमः। ॐ ह्रीं सम्यक् चारित्राय नमः। ॐ नमो अर्हद्भ्यः ईशेभ्यः। ॐ सिद्धेभ्यो नमो नमः। ॐ नमः सर्वसूरिभ्यः उपाध्यायेभ्य ॐ नमः। ॐ नमः सर्वसाधुभ्यः सत्त्वदृष्टिभ्य ॐ नमः। ॐ नमः शुद्धबोधेभ्यश्चारित्रेभ्यो नमो नमः। श्रेयसेस्तु श्रियस्त्वेतादर्हदाद्यष्टकं शुभं स्थानेष्वष्टसुविन्यस्तं पृथग्बीजासमन्वितम्। अद्यं पदं शिरो रक्षेत् परं रक्षतु पालकम्। तृतीयं नयनं रक्षेत् तुर्यं रक्षतु नासिकाम्। पञ्चमं तु मुखं रक्षेत् षष्ठं रक्षतु कण्ठकम्। नाभ्यं तं सप्तमं रक्षेत् पादान्तां चाष्टमं पुनः। अद्यं ताक्षरसंलक्षामक्षरं स्थापयत्सितम्। अग्निज्वाला सदृज्ञाना बिन्दुरेखा समन्वितम्। अग्निज्वाला समाक्रान्ता मनोमलविशोधनम्। देदीप्यमानं हृत्पद्मे तत्पदं नौमि निर्मलम्। पूर्वं प्रणवतः सान्ता सरेफो द्वित्रिपञ्चशान् सप्ताष्टादश सूर्याङ्कान् श्रितो बिन्दुस्वरान् पृथक्। पूजनामादक्षरास्तु पञ्चदर्शनबोधनम्। चारित्रेभ्यो नमो मध्ये ह्रीं सान्तसमलं कृतम्। ॐ ह्रां ह्रीं ह्रूं ह्रूं ह्रें ह्रैं ह्रौं ह्रः असियावुसा सम्यक् दर्शनज्ञानचारित्रेभ्यो ह्रीं नमः। मम दुरि।